Pobre, no me tiene guaso, me vaya de bandinata. Ajah chagah. Aja chagi. Alarkah unmattah. Ashwah ghotakah. Ashwagotika. Ashwatarah. इहा मृग वृक उष्ट्र क्रमेलक उष्ट्री वागी लंबोष्ठी उद्विडालः ऊर्णायु ऋक्ष एडक करी गज हस्ती कुंजर हस्तिनी करिशावक कलभ कृष्णसार कपि वानर ईश कौलेयक किशोर कुक्कुरः शार्नेयः श्वानः कुक्कुरी शुनी शर्मा खरः गर्दभः रासभः खड्गमृगः गृष्टिः गोमायुः श्रीगालः गोधा गोधिका गौः धेनुः गवयः गवयी वनधेनु ग्राहः घोटकः चिक्रोडः चित्रकायः चित्रकः चित्रमृगः छागः तरक्षुः तरणकः नकुलः पृष्ठयः स्थौरी संस्कृतं पठित्वा आनन्दः जायते बलिवर्दः बिडालः बिडाली भल्लुकः महिषः कलुषः महिषी कलुषी मृगः मृगी मार्जारी मेषः लांगुलिन लोमशा लोमशः वृक्षशायिका वृकः वृषभः वराही शूकरी वराहः शूकरः वष्कयः शम्बरः शाखामृगः सल्लकी सल्यकः श्रीगालः गोमायुः श्रीगाली शशः शशकः सरमा सार्मेयः सिंहः केसरी वनाधिपः हयः तुरंगः ऊधस् आपीनम् ककुदः ककुद् खुरः गलकम्बलः पिच्छः दुम्बकः पुच्छः लांगूलम् जयतु संस्कृतं, जयतु भारतम्।